केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः। केषाञ्चिद्बाहवश्छिन्नाश्छिन्नग्रीवास्तथा परे शिरांसि पेतुरन्येषामन्ये मध्ये विदारिताः। विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणाः केचिद्देव्या द्विधा कृताः। विच्छिन्नजङ्घास्त्वपरे पेतुरुर्व्यां महासुराः एकबाह्वक्षिचरणा केचिद्देव्या द्विधा कृताः। छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः। छिन्नेऽपि चान्ये शिरसि पतिताः पुनरुत्थिताः न नृतुश्चापरे तत्र युद्धे तूर्यलयाश्रिताः। कबन्धाश्छिन्नशिरसः खड्गशत्रुष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः। कबन्धाश्छिन्नशिरसः खड्गशत्रुष्टिपाणयः तिष्ठ तिष्ठेति भाषन्तो देवी मन्ये महासुराः। पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्समहारणः। पातितैरथनागाश्वैरसुरैश्च वसुन्धरा अगम्या सा भवत्तत्र यत्राभूत्समहारणः। शोणितौघा महानद्यः सद्यस्तत्र विसुस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम्। शोणितौघा महानद्यः सद्यस्तत्र विसुस्रुवुः मध्ये चासुरसैन्यस्य वारणासुरवाजिनाम्। क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्येक्षयं यथा वह्निः तृणदारुमहाचयम्। क्षणेन तन्महासैन्यमसुराणां तथाम्बिका निन्येक्षयं यथा वह्निस्तृणदारुमहाचयम्। स च सिंहो महानादमुत्सृजन्धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति। स च सिंहो महानादमुत्सृजन् धुतकेसरः शरीरेभ्यो मरारीणामसूनिव विचिन्वति। देव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरैः यथैषां तुषुर्देवाः पुष्पवृष्टिमुचो दिवि। देव्या गणैश्च तैस्तत्र कृतं युद्धं तथासुरैः यथैषां तुषुर्देवाः पुष्पवृष्टिमुचो दिवि। इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये महिषासुरसैन्यवधो नाम द्वितीयोऽध्यायः।